प्रजारजन्मथा आपोजनयथाचनः व्याजस्य समेतने विश्वतः सोमवृष्टिरं भवावाजस्य संकृथे आप्याजस्वमजिन्दव सोम विश्वाभिरोतिभिः भवानः सप्रथस्तमः सन्देवयागुंसि समुजन्तवाजाः संवृष्टिराण्यभिमादिशाः आप्यायमानामृताय सोमदिविश्रवागस्युत्तमानिधिस्वा हरिणीं सुवर्णरजतस्रजा चन्द्रां हिरण्मदीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे लङ्कामश्वं वरुषानहम् अश्वपूर्वां पृथमध्यां हस्तिनाद प्रबोधिनी प्रियं देवीमुपह्वरे श्रीर्मा देवी जुषता तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां दाविहावह्वरे श्रिरं चन्द्रां प्रभासाङ्गिषसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेणश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽच्छबिल्वः तस्य फलानि तपसानुदन्तमाय बाह्या अलक्ष्मीः उपवैतुमां देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशिराम्यहम् अभोजमसुवृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराभरुषां नित्यपुष्टां गरीषणीम् ईश्वरीं सर्वभूतानां तामिहावह्वरे श्रियं मनसः काममाकोटिं वाचः सत्यमशीमहि पशूनां रूपवन्नस्य परिश्रीश्रगताङ्गिषः कर्दमेन प्रजाभूतामधिसम्भवकर्दमा प्रियं वासरमे कुले मातरं पद्ममालिनीम् आपस्सृजन्तुस्तिग्धानि जिह्वीरवसमे गृहे विसदेवीं मातरं श्रियं वासरमे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीम् सूर्यां हिरण्मदीं लक्ष्मीं यादवेदो महावः आर्द्रां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मदीं लक्ष्मीं यादवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वाविन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् वेदसे सुनवामसोपमरातीरतो निरः दिवेदः स्वनः परिषदति दुर्गाणि विश्वानावेव सिद्धुं दुरितात्यग्निः तावद्यवर्णां तपसाज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं वारिरारभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वीबहुलान उर्वी भवातो कायतनयाजषयोः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्ननावाजुदितादिपर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोद्धिविजातनोनाम् कृतराजितकं सहमानमुग्रमग्निगुं हुवेम परमात्सजस्थात् सनः परिषदति दुर्गाणि विश्वाक्षामन्देवो निरुदितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सुनाच्छहोदात् स्वान्था आद्येजनवं विप्रजस्वास्मद्भिन्नसौभगमालिनस्व गोभिर्दुष्टमहिजो निषिक्तन्दवे ऐन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसम्बसानो वैष्णवीं लोकनिहमानिदन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् जनजन्तु देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमोर्जद्वहाना धेनुर्वागस्मानुपसुष्टुदयितो यद्वाग्वदन्ति विचेतनानि राष्ट्रीदेवानान्निषसादमन्द्रा तदस्र ऊर्जन्तु दुहे पजागुंसि त्वस्मिनस्याः परमञ्जगाम गौरीभिमागसलिलादिरक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरामरमे व्योमन् तित उना पुनन्तो प्रणो देवी सरस्वती भीमायै नमः पुष्ट्यै नमः सरस्वत्यै नमः सर्वज्ञायै नमः पार्वत्यै नमः दुर्गायै नमः सर्वाण्यै नमः शिववल्लभायै नमः
वेदवेद्यायै नमः महाविद्यायै नमः विद्यादात्र्यै नमः विशारदायै नमः कुमार्यै नमः त्रिपुरायै नमः बालायै नमः लक्ष्म्यै नमः श्रियै नमः भयहारिण्यै नमः भवान्यै नमः विष्णुजनन्यै नमः ब्रह्मादिजनन्यै नमः गणेशजनन्यै नमः शक्त्यै नमः कुमारजनन्यै नमः शुभायै नमः भोगप्रदायै नमः भगवत्यै नमः भक्ताभीष्टप्रदायिन्यै नमः भवरोगहरायै नमः भव्यायै नमः शुभ्रायै नमः परममङ्गलायै नमः भवान्यै नमः चञ्चलायै नमः गौर्यै नमः चारुचन्द्रकलाधरायै नमः विशालाक्ष्यै नमः विश्वमात्रे नमः विश्ववन्द्यायै नमः विलासिन्यै नमः आर्यायै नमः कल्याणनिलयायै नमः रुद्राण्यै नमः कमलासनायै नमः शुभप्रदायै नमः शुभायै नमः अनन्तायै नमः वृत्तपीनपयोधरायै नमः अम्बायै नमः संहारमसन्यै नमः मृडान्यै नमः सर्वमङ्गलायै नमः विष्णुसंसेवितायै नमः सिद्धायै नमः ब्रह्माण्यै नमः सुरसेवितायै नमः परमानन्ददायै नमः शान्त्यै नमः परमानन्दरूपिण्यै नमः परमानन्दजनन्यै नमः परायै नमः आनन्दप्रदायिन्यै नमः परोपकारनिरतायै नमः परमायै नमः भक्तवत्सलायै नमः पूर्णचन्द्राभवदनायै नमः पूर्णचन्द्रनिभांशुकायै नमः शुभलक्षणसम्पन्नायै नमः शुभानन्दगुणार्णवायै नमः शुभसौभाग्यनिलयायै नमः शुभदायै नमः रतिप्रियायै नमः चण्डिकायै नमः चण्डमथन्यै नमः चण्डदर्पनिवारिण्यै नमः मार्ताण्डनयनायै नमः साध्व्यै नमः चन्द्राग्निनयनायै नमः सत्यै नमः पुण्डरीकहरायै नमः पूर्णायै नमः पुण्यदायै नमः पुण्यरूपिण्यै नमः मायातीतायै नमः श्रेष्ठमायायै नमः श्रेष्ठधर्मात्मवन्दितायै नमः सृष्ट्यै नमः संगरहितायै नमः सृष्टिहेतवे नमः कपर्दिन्यै नमः वृषारूढायै नमः शूलहस्तायै नमः स्थितिसंहारकारिण्यै नमः मन्दस्मितायै नमः स्कन्दमात्रे नमः शुद्धचित्तायै नमः मुनिस्तुतायै नमः महाभगवत्यै नमः दक्षायै नमः दक्षाध्वरविनाशिन्यै नमः सर्वार्थदात्र्यै नमः सावित्र्यै नमः सदाशिवकुटुम्बिन्यै नमः नित्यसुन्दरसर्वाङ्ग्यै नमः सच्चिदानन्दलक्षणायै नमः ॐ ब्राह्म्यै नमः महेश्वर्यै नमः कौमार्यै नमः वैष्णव्यै नमः वाराह्यै नमः इन्द्राण्यै नमः चामुण्डायै नमः महाकाल्यै नमः महालक्ष्म्यै नमः महासरस्वत्यै नमः अन्नपूर्णेश्वर्यै नमः यजमानो वरुन्धे एकादश दशत आलभ्यन्ते एकादशाक्षरा त्रिष्टुप वैष्णुभा पशवः वसूदेवा वरुन्धे वैश्वदेवो वा अश्वः नानादेवत्या पशवो भवन्ति अश्वस्य सर्वत्वाय नानारूपा भवन्ति तस्मात् नानारूपा पशवः बहुरूपा भवन्ति तस्मात् बहुरूपा पशवः समृद्ध्यै नो वा एकस्य राज्यमादत्ते यो राजा सन्राज्यो वा सोमेन यजते देवसुवामेकानि हवी पुंसि भवन्ति एतावन्तो वै देवानागुं सवाः स एवास्मै सवान् प्रयच्छन्ति स एनं पुनः सुवन्ते राज्याय देवसो राजा भवति उद्यद्दिनेशद्युतिगौरमीशा मुक्तुङ्गपीनस्तनलं विहारां माणिक्यदर्वी मधुपात्रहस्तां स्मरामि नित्यं स्मरवैरिकान्ताम् आदाय दक्षिणकरेण सुवर्णदर्वीं दुग्धान्नपूर्णवितरेण च रुक्मपात्रं भिक्षाप्रदाननिरतां नवहेमवर्णाम् अम्बां भजे सकलभूषणभूषिताङ्गीं पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं